श्री सच्चिदानंद सद्गुरु साईनाथ महाराज के जय। ओम ब्राह्मणस्य मुखमासितबाहु राजन्यः कृतः ऊरुतदस्वयुतवैश्याः पदभागुयोदरो अजायतु। धूपं समर्पयामि। चंद्रमा मनसो जातश्चक्षुः सूर्यो अजायतु। श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरुजायतु। दीपं समर्पयामि। धूपदीपान्तरेण महानैवेद्यं निवेदयामि। ॐ प्राणदा अपानदा व्यानदा वरजोदा वरिभूदाः अन्यांस्ते असमदबन्धुहेदयाः पावको असमभ्यग्गो शिवो भुवो। चतुरस्रमण्डलान् कृतवान् तदुपरि नैवेद्यपात्रान् निधाय गायत्रीमन्त्रेण पात्रान् प्रोक्षयेतो। तेन वाह अमृते कृतियो। सत्यन्तवर्तेन परिषिञ्चामि। नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ॐ व्यानाय स्वाहा। ॐ उदानाय स्वाहा। ॐ समानाय स्वाहा। ॐ ब्रह्मणे नमः। नैवेद्यमध्ये वाणीयं समर्पयामि। पुनर्नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ॐ व्यानाय स्वाहा। ॐ उदानाय स्वाहा। ॐ समानाय स्वाहा। ॐ ब्रह्मणे नमः। नैवेद्यं समर्पयामि। हस्तप्रक्षालनं समर्पयामि। मुखप्रक्षालनं समर्पयामि। सद्गुरु साईनाथ देवताभ्यो नमः। प्रार्थनापूर्वक नमस्कारं करोमि। तथा च मङ्गलनीराञ्जनदीपं दर्शयामि। आता आरती सुरू होत आहे। सर्वांनी एका स्वरात आरती म्हणावी। अब आरती शुरू हो रही है, आप सब एक सुर में आरती गाइए। श्री सच्चिदानंद सद्गुरु साईनाथ महाराज के जय। घेऊन पंचारती करू बाबांची आरती करू साईंची आरती करू बाबांची आरती। उठा उठा हो बांधव ओवाळू हार माधव साईर माधव ओवाळू हार माधव। करुणी आशिरमन पाहु गंभीर हे ध्यान साईंचे हे ध्यान पाहु गंभीर हे ध्यान। कृष्णनाथा दत्त साई धरो चित्त तुझे पाये चित्त बाबा पाये धरो चित्त तुझे पाये। आरती साई बाबा सौख्यदाता देवा चरण रजातरी द्यावा दासा विसावा भक्ता विसावा। आरती साई बाबा दारुणी आनंद स्वस्वरूपी राहे रंग मुमुक्ष जनादावी डोळा श्रीरंग डोळा श्रीरंग। आरती साई बाबा दयामनी जैसा भाव दया तैसा अनुभव दाविसी दया घना ऐसी तुझे हे माव तुझे हे माव। आरती साई बाबा तुमचे नाम ध्याता हरि संस्कृति व्यथा अगाध तव करवी मार्ग दाविसी अनाथा दाविसी अनाथा। आरती साई बाबा कलियोगी अवतार सगुण पर ब्रह्म साचार अवतीर्ण झालासे स्वामी दत्त दिगंबर दत्त दिगंबर। आरती साई बाबा आठा दिवसा गुरुवारी भक्त करी तिवारी प्रभु पद पावया भव भय निवारी भय निवारी। आरती साई बाबा माझा निज द्रव्य ठेवा तव चरण रज सेवा मागणी हेची आता तुम्हा देवाधिदेवा देवाधिदेवा। आरती साई बाबा इच्छित दिन चातक निर्मल तोय निज सुख पादावे माधवाया संभळा आपुली भाक आपुली भाक। आरती साई बाबा सौख्यदाता देवा चरण रजातली द्यावा दासा विसावा भक्ता विसावा। आरती साई बाबा जय देव दत्ता अवधूता हो साई अवधूता जोडून करतव चरणी ठेवितो माथा। जय देव अवतरसे तो येता धर्माते ग्लानी नास्ते काना हेतु दाविस निज भजनी दाविस नाना लीला असंख्य रूपानी हरसे लीलांचे तो संकट दिन रजनी। जय देव दत्ता अवधूता हो साये अवधूता जोडून करतव चरणी ठेवी तो माथा। जय देव यवन स्वरूपे क्या दर्शन त्वादिधने संशय निरसुनिया तत्वैता घालविले गोपी चंदा मंदा त्वाचे उद्धरिले मौमिन वंशे जन्मुनि लोका तारिले। जय देव दत्ता अवधूता हो साये अवधूता जोडून करतव चरणी ठेवी तो माथा। जय देव भेद तत्वे हिंदू यवनांचा काही दावायासे झाला पुनरपि नरदेही पावश प्रेमाने तो हिंदू यवनाही दाविस आत्मत्वाने व्यापक साये। जय देव दत्ता अवधूता हो साये अवधूता जोडून करतव चरणी ठेवी तो माथा। जय देव देवा साये नाथा तत्पद नत भावे परमाया मोहित जन मोचन जनि भावे त्वत्कृपये सकलांचे संकट निरसावे देशील तर दे त्वद्दश कृष्णाने गावे। जय देव दत्ता अवधूता हो साये अवधूता जोडून करतव चरणी ठेवी तो माथा। जय देव शिर्डी माझे पंढरपूर साई बाबा रमावर बाबा रमावर साई बाबा रमावर शुद्ध भक्ती चंद्र भागा भाव कुंडलिक जागा कुंडलिक जागा भाव कुंडलिक जागा याहू याहू अवघे जन करू बाबांचे वंदन साईंचे वंदन करू बाबांचे वंदन करू म्हणे बाबा साई धाव पाव माझी आई पाव माझी आई धाव पाव माझी आई। घालीन लोटांगण वंदीन चरण डोळ्यान पाहिन रूप तुझे प्रेमे अलंगिन आनंद पूजिन भावे वाळीन म्हणे नाम त्वमेव माता पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देव देव। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतिस्वभावात् करोमि यज्ञं सकलं परस्मै नारायणाय समर्पयामि। अच्युतं केशवं राम नारायणं कृष्णदामोदरं वासुदेवं हरिं श्रीधरं माधवं गोपिकावल्लभं जानकी नायकं रामचन्द्रं भजे। हरे राम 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 हरे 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 कृष्ण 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 हरे हरे। श्री गुरुदेवा दत्ता हरि ओम। यज्ञेन यज्ञमयजन्त देवा स्थानि धर्माणि प्रथमानि आसन्न देहनाकं महिमानसचन्द्रत्र पूर्वे साध्या सन्ति देवाः। ॐ राजाधिराजाय। राजाय प्रधेयसायिने नमो वयं वै श्रवणाय कुर्महे सवे कामान काम कामाय मह्या कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः। ॐ स्वस्ति साम्राज्यं भोज्यं स्वराज्यं वैराज्यं वारमेष्यं राज्यं महाराज्यमाधिपत्यमयं समन्तवर्या ईशा सार्वभौमः सर्व युषान्दादा परार्धात् पृथिव्यै समुद्रपर्यन्ताय एकराळिति ततः विगेतो मरुतः परवेष्टार मरुतस्यानुवसङ्ग्रहे आवीक्षतस्य कामपरे विषवे देवा सभा सदयति श्रीनारायण वासुदेवा य सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। अनंता तुला ते कसे रे स्तवावे अनंता तुला ते कसे रे नमावे अनंत मुखाचा श्री शेषगाता नमस्कार साष्टांग श्री साईनाथा मरावे मने पदानित्य भावे पुरावे करे भक्तीसाठी स्वभावे तरावे जगातारुणी मायताता नमस्कार साष्टांग श्री साईनाथा वशे जो सदा दावया संत लीला विषयान लोका परिजनाला पर्यंतरे ज्ञान कैवल्यदाता नमस्कार साष्टांग श्री साईनाथा बराला दला जन्म महामानवाचा नरासार्थका साधनी भूत साचा धरो साई प्रेमा गळाया अहंता नमस्कार साष्टांग श्री साईनाथा करावे करे सान अल्पज्ञ बाला करावे अमाधन्य चुंबन गाला मुखी घाल प्रेमे खरा ग्रास आता नमस्कार साष्टांग श्री साईनाथा सुराधिक ज्यांच्या पदावंदिताते सुखाधिक जाते समानात्म देते प्रयागादि तीर्थे पदी नम्र होता नमस्कार साष्टांग श्री साईनाथा तुझ्या ज्या पदा पाहता गोपबाली सदा रंगलेचे स्वरूपे मिळाली करे रास क्रीडा सवे कृष्णनाथा नमस्कार साष्टांग श्री साईनाथा तुला मागतो मागणी एक द्यावी करा जोडितो देन अत्यंत भावी भवी मोहनी राज हातारी आता नमस्कार साष्टांग श्री साईनाथा। ऐसा ये वासाई दिगंबरा अक्षय रूपावतारा सर्व व्यापक तू सारा अनुसयात कुमारा बाबा येवा काशे स्नान जपा प्रतिदिवसे कोल्हापुर भिक्षेसी निर्मल नदी तुंगा। जलप्राशे निदरामाहुरदेशे ऐसा येवा जोळे लोंबत सेवा करे कुशल मरोधारे भक्तावर सदा सुखकारे देशल मुक्ते चारे ऐसा येवा पाये पादुका जपमाला कमंडलो मृगछाला धारण कर सेवा नाग जटा मुकुट शोभतो माथा ऐसा येवा तत्पर तुझाया जे ध्याने अक्षय कांते सदनी लक्ष्मी वास करे रजनी रक्षस संकट वारुणी ऐसा येवा या परिधान तुझे गुरुराया दृश्य करे नयनाया पूर्णानंद सुखे ही काया लाभ से हर गुण गाया ऐसा येवा साई दिगंबरा अक्षय रूपावतारा सर्वै व्यापक तो सारा अनुसया त्रिकुमारा बाबा येवा सदा सत्स्वरूपं चिदानन्दकन्दं जगत्सम्भवस्थान संहार हेतुं स्वभक्ते क्षयामानुषं दर्शयन्तं नमामीश्वरं सद्गुरुं साईनाथं भवद्वान्तविद्वौ समार्तण्डमिड्यं मनोवागतीतं मुनिर्ध्यानगम्यं जगद्व्यापकं निर्मलं निर्गुणं त्वा नमामीश्वरं सद्गुरुं साईनाथं भवाम्बोधिमग्नार्दितानां जनानां स्वपादाश्रितानां स्वभक्ते प्रियाणां समुद्धारणार्थं कलौ सम्भवन्तं नमामीश्वरं सद्गुरुं साईनाथं सदा निम्बवृक्षस्य मूलाधिवासात् सुदास्त्राविनन्ति तमप्याप्रियन्तं तरुं कल्पवृक्षाधिकं साधयन्तं नमामीश्वरं सद्गुरुं साईनाथं सदा कल्पवृक्षस्य तस्याधिमूले भवद्भावबुद्ध्या सपर्यार सेवां नृणां कुर्वतां मुक्तिमुक्ते प्रदत्तं नमामीश्वरं सद्गुरुं साईनाथं अनेकाश्रुतातर्कलीलाविलासै समाविष्कृतेशानवास्वत्प्रभावम् अहं भावहीनं प्रसन्नात्मभावं नमामीश्वरं सद्गुरुं साईनाथं सतां विश्रमाराममेवाभिरामं सदा सज्जनैः स्तुतं सन्नमद्दे जनामोदतं भक्तभद्रा प्रदत्तं नमामीश्वरं सद्गुरुं साईनाथं अजन्माद्यमेकं परब्रह्म साक्षात् स्वयं सम्भवं राममेवावतीर्णं भवद्दर्शनात् सम्पुणेताः प्रभोऽहं नमामीश्वरं सद्गुरुं साईनाथं श्री साईश कृपानिधे नृणां सर्वार्थ सिद्ध प्रदा युष्मत्पादरज प्रभावमतुलं धाता विवक्ता क्षमः सदभक्त्या शरणं कृताञ्जलिपुट सम्प्राप्तोऽस्मि प्रभु श्रीमत्साई परेश पादकमलान् ज्ञान्यं शरण्यं मम साई रूपधर राघवोत्तमं भक्तकामविबुधध्रुवं प्रभु माययोपहत चित्तशुद्धये। चिन्तयाम्यमहर्निशं मुदा शरच्छुदांशं प्रतिमां प्रकाश कृपादपत्रं तव सायिनाथ त्वदीयपादाब्जसमाश्रितानां स्वच्छाय याता मम पाकरोतु उपासना दैवत सायिनाथ तवैर्मयोपासनिनास्तु तस्वं रमेन्मनोन्मे तव पादयुगमे रङ्गायताब्दे मकरन्दलुब्धः अनेकजन्मार्जितपापसंशयो भवेत् भवत्पादसरोजदर्शनात् क्षमस्व सर्वान् अपराधपुण्यकान् प्रसीद साई सद्गुरु दयानिधि श्री साईनाथ चरणामृत पूर्ण चित्ता तत्पाद सेवनरता सततं च भक्त्या संसार जनियदरितौ भवनिर्गतास्ति कैवल्यधाम परमं समवाप्नुवन्ति स्तोत्रमेतत् पठे भक्त्या यो नरस्तन्मना सदा सद्गुरु साईनाथस्य कृपा पात्रं भवे ध्रुवं करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा पराधं वीतमवीतं वा सर्वमेतच्छमस्व। जय जय करुणाब्धि श्री प्रभु साईनाथ श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। राजे सच्चिदानंद सद्गुरु साईनाथ महाराज की जय।